श्री गुरुभ्यो नमः। निगमाय सुकर्मबोधिने मुनये जैमिनये च सूत्रिणे शबराय च भाष्यकारिणे नम ईशाय कुमारिलात्मने। सम्प्रति स्वयमिति पाठ्यक्रमे स्मः। तत्र मीमांसा दर्शनस्य परिचयः इति विषयः प्रचलति। अस्माभिः मीमांसा दर्शनस्य परिचयप्रदानार्थमेव अयं पाठ्यक्रमः विरचितः। मीमांसा शास्त्रे प्रतिपाद्यमानाः ये विषयाः सन्ति तेषां परिचयं प्रदातुम् एतादृशः प्रयासः अहं डॉक्टर श्रीराम एएस काशी हिंदू विश्वविद्यालयस्य संस्कृतविद्या धर्मविज्ञानसंकायस्य धर्मशास्त्र मीमांसा विभागे सहायकाचार्यः अस्मि। सर्वेभ्यः स्वागतम्। अस्मिन् पाठे कः विषयः दृश्यते इत्युक्ते अर्थसंग्रहानुसारेण अर्थवादः इति विषयः दृश्यते। अर्थसंग्रहाख्ये ग्रन्थे अर्थवादस्य विवरणं कथं दृश्यते इति विचारः। पूर्वं तु मीमांसाशास्त्रप्रवेशिनी इति ग्रन्थम् आश्रित्य विवरणम् अवलोकितम्। एवं कुत्र कुत्र कीदृशः अर्थवादो भवति, अर्थवादविभागे कारणं किम्, अर्थवादस्य लक्षणं किम्, अर्थवादस्य उदाहरणं किम् इत्यादिकम् अस्माभिः दृष्टम्। अर्थसंग्रहाख्ये ग्रन्थे यत् विवरणं दृश्यते तस्य प्रदर्शनं सम्प्रति क्रियते। चित्रमुखेन आदौ दृष्ट्वा यत्र पूर्वपाठापेक्षया विवरणम् आधिक्येन अपेक्षितमस्ति तस्यैव विवरणं दृश्यते। यतः पूर्वपाठस्यैव अग्रिमभागः, पूर्वं यत् विवरणं दत्तमस्ति तादृशमेव विवरणम् अत्रापि स्वीकर्तव्यं। विशेषविचारः यत्र भवति तत्रैव अस्माभिः विवरणं क्रियते। मीमांसा परिचयः इति मॉड्यूल् नाम भवति। चतुर्थः परिचयः। षोडशसङ्ख्याकः पाठः भवति। अर्थवादस्य लक्षणं किम्, अर्थवादस्य उदाहरणं किम्, अर्थवादस्य विभागाः के इति अर्थवादानुसारेण अर्थसंग्रहानुसारेण क्रियते। पूर्व निरूपितं वेदस्य पंचभागाः सन्ति। वेद का 5 विभाग है। विधि है, मंत्र है, नामधेय है, निषेध है, अर्थवाद है। इन 5 भाग में से एक भाग है वेद का अर्थवाद है। अर्थवाद का लक्षण बनता है प्राशस्त्य निंदान्यतरपरम वेदवाक्यम। यत् वेदवाक्यम प्राशस्त्यम करोति, निंदां करोति, तद्वाक्यम अर्थवादः। तर्हि प्राशस्त्यस्य अपेक्षा कुत्र एवं निंदायाः अपेक्षा कुत्र इति पूर्वं न चिंतितम्। प्राशस्त्य की अपेक्षा कब है, निंदा की अपेक्षा कब है, अभी विचार करेंगे। जिस विधि से जिस याग का विधान किया गया है उस याग का विषय संदर्भ में प्रशंसा की अपेक्षा है, स्तुति की अपेक्षा है। जिस निषेध वाक्य से जिसका निषेध किया गया है उस निषेध्य पदार्थ का निंदा चाहिए, तभी उसमें प्रवृत्ति नहीं होती। विधेय पदार्थ में प्रवृत्ति के लिए प्रशंसा चाहिए, निषेध्य पदार्थ में निवृत्ति के लिए निंदा चाहिए। इसे प्राशस्त्य की अपेक्षा है, निंदा की अपेक्षा है। एवं प्राशस्त्य निंदयोः समर्पकं वाक्यम। प्राशस्त्यम यत् वाक्यम समर्पयति, निंदां यत् वाक्यम समर्पयति तद्वाक्यम अर्थवादः। अर्थवादस्य प्राधान्येन विभागद्वयम्। यतोहि वाक्यद्वयं लभ्यते, विधिवाक्यं निषेधवाक्यमिति। निषेध्यस्यापि निंदापेक्षा, विधेयस्यापि स्तुत्यपेक्षा अस्ति। एवं तदनुसारेण विभागद्वयं भवति, विधिशेषः निषेधशेषः। एवं सुलभेनापि एतद् ज्ञातुं शक्यते। विधेः पार्श्वे विद्यमानः अर्थवादः विधिशेषः, निषेध पार्श्वे विद्यमानः अर्थवादः निषेधशेषः इति। विधि के पास जो अर्थवाद रहता है वो विध्यर्थवाद है अथवा विधिशेष है। निषेध वाक्य के साथ जो अर्थवाद रहता है वो निषेधशेष है अथवा निषेध अर्थवाद है। अर्थवाद का प्रकारांतर से 3 प्रकार है, गुणवाद, भूतानुवाद, भूतार्थवाद, गुणवाद, अनुवाद। ऐसा इन 3 प्रकार के बारे में पहले देखे थे।
विधि का उदाहरण है वायुव्यम श्वेतम आलभेत भूतिकामः, ऐसे विधि वाक्य है। उसके पास जो अर्थवाद है उसको विधिशेष मानते। निषेध है बरिहि रजतम नदेयम, उस निषेध के पास जो अर्थवाद है उसको निषेध शेष मानते। इसको पहले पाठ में हम देखे थे। लक्षणा से अर्थ लेंगे ऐसा विचार आया। अर्थवाद क्या करता है? लक्षणा से स्तुति समर्पण करता है, लक्षणा से निंदा समर्पण करता है, न तो शक्ति से, ऐसा विचार आया है। तो मीमांसा दर्शन में कितनी वृत्ति है? शक्ति है, लक्षणा है, गौणी है। मीमांसा में 3 वृत्ति है, शक्ति ही लक्षणा गौणी एवं वृत्तित्रयम् अंगीक्रियते मीमांसायाम। शक्त्या यह अर्थः लभ्यते सह शक्यार्थः। लक्षणावृत्ति से जो अर्थ आएगा उस अर्थ को लक्ष्यार्थ कहते। गौणी वृत्ति से जो अर्थ आता है उसको गौण्यर्थ कहते। जैसे गंगायाम घोषः, गंगा नदी में गांव है, ऐसा वाक्य। लेकिन ये बाधित अर्थ को प्रतिपादन कर रहा है। जब शक्ति से अर्थ लेंगे, गंगा पद का अर्थ है शक्ति से गंगा नदी, गंगा प्रवाह। घोष पद का अर्थ है शक्ति से गांव, गंगा नदी में गांव है, ऐसा अर्थ प्रतीत हो रहा है। लेकिन गंगा नदी में गांव नहीं हो सकता है, गंगा प्रवाह में गांव नहीं हो सकता है। ये बाधित अर्थ को बता रहा है। इसलिए शक्यार्थ का त्याग करेंगे। शक्यार्थ का त्याग करके गंगा पद का अर्थ लेंगे गंगा तीरे, गंगा तीरम, ऐसा अर्थ लेंगे। गंगा किनारे पे गांव है, ऐसा अर्थ लेंगे। गंगा पद का अर्थ गंगा किनारे, ऐसा लेंगे। इस तरह का अर्थ कैसे आया? लक्षणा से आया। शक्य संबंधो लक्षणा, बोध्य संबंधो लक्षणा, ज्ञाप्य संबंधो लक्षणा, ऐसा लक्षण का, लक्षणावृत्ति का लक्षण है। एवं एतादृश रूपः अर्थः लक्षणीया भवति। एवं अर्थवाद संदर्भेपि स्तुतिरूपः अर्थः, निंदारूपः अर्थः लक्षणीया लभ्यते। एवं गंगा नद्याम आभीरपल्ली, गोषः नाम आभीरपल्ली, गंगा नदी तीरे आभीरपल्ली इति अर्थः अत्र स्वीक्रियते। एवं अर्थवाद संदर्भेपि लक्षणायाः अपेक्षा अस्ति। एवं विरोधे गुणवादः इति श्लोकस्यापि अर्थः अस्माभिः अवलोकितः। अर्थवादस्य प्रकारत्रयमपि अस्माभिः चिंतितम्। प्रत्यक्ष वगैरह प्रमाण से जब विरोध दिखता है उस संदर्भ में उस अर्थवाद को गुणवाद कहते। आदित्यो यूपः, ये इसके बारे में हम विचार किए हैं। अनुवाद के बारे में भी विचार हुआ है। अग्नि ही हिमस्य भेषजम, ऐसा। भूतार्थवाद का भी उदाहरण है। इंद्रो वृत्राय वज्रम उदयच्छत। भूतानुवाद जग में भूतार्थवाद को मानेंगे। अर्थवाद का प्रयोजन क्या है? अर्थवाद क्यों चाहिए? आलस्यादिवशाद अप्रवृत्तमानस्य पुंसः रुच्युत्पादन द्वारा प्रवृत्ति जननम। प्रवृत्ति कराने के लिए अर्थवाद की अपेक्षा है, क्योंकि 100 बार विधान करने से भी पुरुष की प्रवृत्ति नहीं होती, रुचि से प्रवृत्ति होती है। उस रुचि का उत्पादन करता है अर्थवाद, इसलिए अर्थवाद की अपेक्षा है। एवं अर्थविवृत्ति इति ग्रंथः अस्माभिः प्रणीतः। श्री वेंकटेश्वर वेद विश्वविद्यालयेन अयं ग्रंथः प्रकाशितः। एतद् ग्रंथानुसारेण अर्थसंग्रहस्य पंक्त्यर्थं पश्यामः। अर्थसंग्रहे अर्थवाद विषये कीदृशी पंक्तिः इत्युक्ते प्राशस्त्य निंदान्यतरपरं वाक्यम अर्थवादः इति लक्षणं पूर्वमपि चिंतितम्। जो वेदवाक्य प्राशस्त्य समर्पण करता है, स्तुति का समर्पण करता है, जो अथवा निंदा का समर्पण करता है, उस अर्थवाद वाक्य को अर्थवाद कहते। तस्य च लक्षणीया प्रयोजनवदर्थ पर्यवसानम। लक्षणीया, लक्षणावृत्ति से, शक्ति से नहीं है, लक्षणावृत्ति से प्रयोजनवत् अर्थ को लेंगे, प्रयोजन विशिष्ट अर्थ को लेंगे। लक्षणावृत्ति से जब अर्थ बताएंगे तभी अर्थवाद सार्थक बनेगा। तथा ही उसका विवरण कर रहे हैं। अर्थवाद वाक्यम ही स्वार्थ प्रतिपादने प्रयोजनाभावात्। जब स्वार्थ का प्रतिपादन करेगा अर्थवाद, जब शक्यार्थ का प्रतिपादन करेगा, तब कुछ प्रयोजन नहीं मिलेगा। वायु शीघ्रगामिनी देवता, वायु क्षिप्रा देवता, वायु जल्दी चलने वाली देवता, ऐसा कहने से कुछ फल नहीं मिलेगा, कुछ प्रयोजन नहीं है। विधेय निषेध्योः प्राशस्त्य निंदितत्वे लक्षणया प्रतिपादयति। तर्हि किं करोति अर्थवादः इत्युक्ते
विध्यपेक्षा का अस्ति निषेधस्य अपेक्षा का अस्ति इति दृष्ट्वा विधेय निषेध्ययोः, विधेय जो पदार्थ है याग, निषेध जो पदार्थ है कलंज भक्षण वगैरह, प्राशस्त्य निंदितत्वे लक्षणया प्रतिपादयति, प्राशस्त्यं वा निंदां वा लक्षणया अर्थवादः समर्पयति। स्वार्थ मात्र परत्वे अनर्थक्य प्रसंगात्, यदि स्वार्थं प्रतिपादयति तर्हि वैयर्थ्यं स्यात्, शक्यार्थं यदि प्रतिपादयति तर्हि वैयर्थ्यं स्यात्। आम्नायस्य क्रियार्थत्वात्, आम्नायः वेदः कुतः किमर्थम् अपेक्षास्ति वेदस्य इत्युक्ते क्रियार्थत्वात्, अंशत्रयोपेत भावना प्रतिपादकत्वात् आम्नायस्य अपेक्षास्ति। अंशत्रय विशिष्ट साध्य साधन इति कर्तव्यता विशिष्ट भावनां प्रतिपादयति अर्थवादः। वेदवाक्यं भावनां त्रय अंशत्रय विशिष्टां भावनां प्रतिपादयति, न च इष्टापत्तिः अर्थवादस्य वैयर्थ्यं भवतु इति वक्तुं न शक्यते। कुतः स्वाध्यायो अध्येतव्यः इत्यध्ययनविधिना सकलवेदाध्ययनं कर्तव्यमिति बोधयता सर्ववेदस्य प्रयोजनवदर्थपर्यवसायित्वं सूचयता उपात्तत्वेन अनर्थक्यानुपपत्तेः। स्वाध्यायो अध्येतव्यः इति अध्ययनविधिः, अध्ययनविधिः किं वदति इत्युक्ते सकलस्य वेदस्य कर्तव्यतां बोधयता सर्वस्यापि वेदस्य अध्ययनं कर्तव्यम् इति बोधयति। तावन्मात्रं वदति वा? नास्ति। सर्वस्यापि वेदस्य प्रयोजनवदर्थपर्यवसायित्वं, सर्वोऽपि वेदः प्रयोजनविशिष्ट अर्थपर्यवसायी इति बोधयति। नाम सर्वस्यापि वेदस्य अर्थो अस्ति, अर्थस्य प्रयोजनमपि अस्ति इति। यस्मात् कारणात् अध्ययनविधिः ब्रूते तस्मात् कारणात् वेदभागस्य अर्थवादस्यापि अर्थः अस्ति, प्रयोजनमस्ति इति अर्थवादः सार्थकः इत्येव अस्माभिः अङ्गीकर्तव्यं। शक्यार्थं स्वीकृत्य अर्थवादानां वैयर्थ्यम् इति न वक्तव्यम्। अनुपपत्तेः एवम् अर्थवादस्य द्वैविध्यमपि अत्र अग्रे निरूप्यते। सः द्विविधः विधिशेषो निषेधशेषश्चेति अस्माभिः चित्रमुखेन एतद् दृष्टमस्ति। तत्र वायुव्यं श्वेतमालभेत भूतिकामः इत्यादि विधिशेषस्य वायुर्वै क्षेपिष्ठा देवता इत्यादेः विधेयार्थ प्राशस्त्यबोधकतया अर्थवत्वम्। विधेयः यः अर्थः यागादिरूपः तादृश यागस्य प्राशस्त्यं समर्पयति इत्यतः वायुर्वै क्षेपिष्ठा देवता इत्याद्यर्थवादाः प्रयोजनवन्तः भवन्ति, अर्थवादानां प्रामाण्यं भवति, प्रयोजनमस्ति इति। तादृश अर्थवादः कुत्र लभ्यते इत्युक्ते वायुव्यं श्वेतमालभेत भूतिकामः इति विधिसन्निधौ लभ्यते, अतः विधिशेषः इति नाम। एवं बर्हिषि रजतं न देयम् इत्यादि निषेधशेषस्य, बर्हिषि रजतं न देयम् इति निषेधः, निषेधवाक्यं, निषेधवाक्यस्य पार्श्वे स्वरोदीति अदरोदी तद्रुद्रस्य रुद्रत्वम् इत्येवं निषेधः लभ्यते, अतः तस्य निषेधस्य निन्दितत्वबोधकतया अर्थवत्वम्, एतादृश अर्थवादस्य सार्थक्यमस्ति, निन्दां समर्पयति इत्यतः। न च प्राशस्त्यादिबोधस्य निष्प्रयोजनत्वेन न अर्थवादस्य अर्थवत्वम् इति वाच्यम्। अर्थवादस्य वैयर्थ्यं खलु, किमर्थम् अर्थवादानां प्रयोजनमस्ति वा, प्राशस्त्यस्य अपेक्षा का अस्ति इति न वक्तव्यम्। किमर्थम्? अग्रे निरूपणं क्रियते। आलस्यादिवशाद् अप्रवृत्तमानस्य पुंसः प्रवृत्त्यादिजनकत्वेन तद्बोधस्य उपयोगात्। यः पुरुषः आलस्यवशेन तस्मिन् कर्मणि न प्रवर्तते तादृशपुरुषे प्रवृत्ति संपादनार्थं, रुचि उत्पादनद्वारा प्रवृत्ति संपादनार्थम् एतादृश अर्थवादस्य अपेक्षा भवति। अतः अयम् अर्थवादः अपेक्षितः तद्बोधस्य उपयोगात्। एतादृशबोधस्य अर्थवादस्य, अर्थवादेन यादृश प्राशस्त्यं बोध्यते, अर्थवादेन यादृशी निन्दा बोध्यते, तादृश प्राशस्त्यस्य वा निन्दाया वा अपेक्षा अस्ति इति ग्रन्थे निरूप्यते। सः पुनस्त्रेधा, नाम अर्थवादस्य पुनः त्रैविध्यमस्ति इति निरूपणं। विरोधे गुणवादस्यात् अनुवादोवधारिते भूतार्थवादस्तद्धानात् अर्थवादस्त्रिधा मतः इत्येवं प्रकारेणापि अर्थवादस्य त्रैविध्यम् इति निरूपितं। पूर्वमपि अस्माभिः चित्रे दृष्टमस्ति। अस्य अर्थः कः? प्रमाणान्तरेण विरोधे सति अर्थवादः गुणवादः, अन्यत् प्रमाणं प्रमाणान्तरं, प्रमाणान्तरेण विरोधः प्रमाणान्तरविरोधः, तस्मिन् प्रमाणान्तरविरोधे इति। एवम् अन्येन प्रमाणेन यदा विरोधो भवति तस्मिन् सन्दर्भे यः अर्थवादः तादृश विरुद्धार्थप्रतिपादकः अर्थवादः गुणवादो भवति। आदित्यो यूपः इत्यादि। यूप आदित्य अभेदस्य प्रत्यक्षबाधितत्वात्। आदित्यो यूपः इति आदित्ययूपयोर्मध्ये अभेदः प्रदर्श्यते, उभयोर्मध्ये भेदो नास्ति, पदार्थद्वये भेदो नास्ति। यूपः अन्यो नास्ति, आदित्यः अन्यो नास्ति, आदित्यः एव यूपः, सूर्यः एव यूपः इति अत्र निरूपितमस्ति। यूप आदित्य भेदस्य प्रत्यक्षबाधितत्वेन,
बाधितत्वात् आदित्यवत् उज्ज्वलत्वरूपगुणः अनेन लक्षणया प्रतिपाद्यते। तर्हि आदित्यपदं किं समर्पयति, कम् अर्थं प्रकाशयति इत्युक्ते आदित्ये यादृशं चाकचक्यादिकमस्ति, उज्ज्वलत्वरूपः गुणः अस्ति, तादृशगुणोपेतः यूपः इति यूपस्य स्तुतिः अत्र लक्षणया प्रतिपाद्यते, लक्षणया ज्ञायते। प्रमाणांतर अवगतार्थबोधकः अर्थवादः अनुवादः अन्येन प्रमाणेन अवगतं ज्ञातम् अर्थं यः अर्थवादः प्रकटयति सः अर्थवादः भवति अनुवादः। यथा अग्निर्हिमस्य भेषजम् इति, अत्र हिमविरोधित्वस्य अग्नौ प्रत्यक्ष अवगतत्वा, हिमविरोधी अग्नि इति प्रत्यक्षप्रमाणेन ज्ञातमस्ति पूर्वमेव, अनेन वेदवाक्येनैव ज्ञातव्यम् इति नास्ति। तथापि एतादृश अर्थं ज्ञापयति इत्यतः अनेन अर्थवादेन स्तुतिः समर्प्यते इत्येव चिन्तनीयम्। अग्नेः स्तुतिः इति अस्माभिः चिन्तयितुं शक्यते। एवम् एतादृश स्थावकरूपः अर्थवादः अथवा अनुवादसमर्पकः अर्थवादः अयम् एकः अर्थवादस्य एकः प्रकारः इति ज्ञायते। प्रमाणान्तरविरोध तत्प्राप्तिरहितार्थबोधकः अर्थवादः भूतार्थवादः, भूतार्थवादः इति तृतीयः प्रकारः भवति। प्रमाणान्तरविरोध, अन्येन प्रमाणेन विरोधोपि न भवति, प्राप्तिरहित, अन्येन प्रमाणेन यदा प्राप्तिरपि न भवति, एवं राहित्यस्य योजनम् उभयत्रापि कर्तव्यं। प्रमाणान्तरविरोधराहित्यं, प्रमाणान्तरप्राप्तिराहित्यम् इति अन्वयः कर्तव्यः। एतादृश अर्थद्वयं यत्र भवति, प्रमाणान्तरेण विरोधोपि यत्र न भवति, प्रमाणान्तरेण प्राप्तिरपि यत्र न भवति, तस्मिन् सन्दर्भे यः अर्थवादः सः भूतार्थवादः। इन्द्रो वृत्राय वज्रम् उदयच्छत् इति अस्य तृतीय अर्थवादस्य भूतार्थवादस्य उदाहरणम्। एवम् अर्थवादस्य सन्दर्भे यत् विवरणम् अस्ति तादृशविवरणम् अत्र दत्तमस्ति। अर्थवादस्य विवरणम्, एवम् अर्थवादस्य विभागद्वयम्, अर्थवादस्य एवं विभागः, विधिशेषः, विधिशेषस्य पार्श्वे एवं यः अर्थवादो, विधेः पार्श्वे यः अर्थवादो भवति सः विधिशेषः इति। वायुव्यं श्वेतमालभेत भूतिकामः इति विधिसन्निधौ श्रूयमाणेन अर्थवादेन वस्तुतः ग्रन्थे संपूर्ण अर्थवादः न दत्तः। वायुर्वै क्षेपिष्ठा देवता वायुमेव स्वेन भागदेनोपधावति स एवैनं भूतिं गमयति इति संपूर्णः अर्थवादः। अस्य अर्थवादस्य कः लाभः इत्युक्ते प्राशस्त्यरूपार्थः अत्र स्वीक्रियते। यतोहि विधिः वायुदेवताकं श्वेतपशुद्रव्यकं भूतिफलकं यागं विधत्ते। विधिः यागस्य स्तुत्यपेक्षा अस्ति, विधेयस्य यागस्य स्तुत्यपेक्षा अस्ति। पार्श्वे अर्थवादः अस्ति वायुः क्षिप्रगामिनी देवता इत्यर्थप्रकाशकः। अयं शक्यार्थः, वायुः शीघ्रं चलति, वायु जल्दी चलता है, ये शक्यार्थ है। शक्यार्थ को लेने से कुछ प्रयोजन नहीं है, इसलिए शक्यार्थ को छोड़ के लक्ष्यार्थ को लेंगे। जब लक्ष्यार्थ को लेंगे, विधि के पास जिस लिए अर्थवाद है, इसलिए विधि के लिए जिस तरह का अर्थ का अपेक्षा है उस तरह का अर्थ को लेंगे। विधि को प्राशस्त्य का अपेक्षा है, इसलिए प्राशस्त्य को लेंगे। यह अर्थवादः, अयम् अर्थवादः प्राशस्त्यं समर्पयति विध्यनुसारेण, विध्यपेक्षानुसारेण। एवञ्च प्राशस्त्यरूपम् अर्थम् अयम् अर्थवादः समर्पयति। अयं यागः प्रशस्तः, वायुदेवताकः श्वेतपशुद्रव्यकः भूतिफलकः अयं यागः प्रशस्तः इति संपूर्ण अर्थवादः लक्षणया प्राशस्त्यं रूपम् अर्थं समर्पयति। एवम् एतादृशः अर्थवादः भवति विध्यर्थवादः। एवं पदैकवाक्यता इति विचारोपि अग्रिमपाठे भवति। पदैकवाक्यता संदर्भे किञ्चित् वदामि। पदकार्यमिदस्ति तत् पदकार्यम् अर्थवादः करोति इत्यतः पदैकवाक्यता इति। वस्तुतः वाक्यं वाक्यं भिन्नं, विधिवाक्यम् अन्यत्, अर्थवादवाक्यं भिन्नं। वाक्यद्वयं भिन्नमस्ति चेदपि अस्माभिः वाक्यस्य संपूर्णः अर्थवादः वाक्यरूपः सः अर्थवादः प्राशस्त्यरूपं पदार्थं समर्पयति, पदस्य अर्थं समर्पयति इत्यतः तादृशपदार्थस्य विधिवाक्येन साकम् अन्वयः। एवं संपूर्णस्य अर्थवादस्य स्थाने पदं भवति प्रशस्तः इत्येवं रूपः। संपूर्णस्य अर्थवादस्य विधिवाक्यस्य यः अर्थः तादृश अर्थेन साकं पदार्थस्य संयोजनं कर्तव्यम्। एवं पदकार्यं जातम् इत्यतः पदैकवाक्यता, पदार्थेन साकम् एकवाक्यता, पदैकवाक्यता इति विवरणं
शास्त्रेषु दीयते। एवं पदैकवाक्यतां प्राप्य अर्थवादः धर्मे प्रमाणम्। वस्तुतः अर्थवादवाक्यं स्वतः प्रमाणं धर्मे न भवति, विधिवाक्येन सह एकवाक्यतां प्राप्य प्रमाणं भवति। यतोहि अर्थवादः ज्ञातार्थप्रतिपादकः, क्वचित् सिद्धार्थबोधकः, क्वचित् ज्ञातार्थबोधकः, क्वचित् बाधितार्थबोधकः। अतः अर्थवादानां कदाचित् प्रामाण्यं न स्यात्। अतः विधिवाक्येन सह एकवाक्यतां प्राप्य अर्थवादः धर्मे प्रमाणं भवति, स्वातन्त्र्येण नास्ति इति। विधिनिरूपणसमनन्तरमेव अर्थवादानां निरूपणं शास्त्रेषु क्रियते। एवं एकवाक्यता इति विषयः अर्थवादसन्दर्भे पदैकवाक्यता इति विचारः अपि भवति। एवं विधिना त्वेकवाक्यत्वात् इति सूत्रानुसारेण विधिना तु एकवाक्यत्वात्, विधिना तु इति पूर्वपक्षस्य निरासार्थं पूर्वम् आम्नायस्य क्रियार्थत्वात् अनर्थक्यं तदर्थानां तस्मात् अनित्यम् उच्यते इति वेदस्य अर्थवादभागस्य अनित्यम् अप्रामाण्यमुक्तं। यतोहि आम्नायः अंशत्रयोपेत भावनाप्रतिपादकः परन्तु क्रियाप्रतिपादकः। प्रकृते अयम् अर्थवादः अंशत्रयोपेत भावनां न प्रतिपादयति। साध्यं साधनम् इति कर्तव्यता इति अंशत्रयं तादृश अंशत्रयोपेत भावनां प्रतिपादयति इति शास्त्रे निरूप्यते। तस्मात् एतादृश अर्थवादः अप्रमाणमिति पूर्वपक्षे निरूपणं कृत्वा सिद्धान्ते विधिनात्वेकवाक्यत्वात् इति सूत्रानुसारेण एकवाक्यतां प्राप्य विधिवाक्येन साकम् अर्थवादः धर्मे प्रमाणं भवति इति वेदरूपेणापि वेदस्य विभागरूपेणापि चिन्तयामः, धर्मप्रमाणरूपेणापि चिन्तयितुं शक्यते। विध्यर्थवाद मन्त्रस्मृत्याचार नामधेय वाक्यशेष सामर्थ्यानि इति धर्मे 8 प्रमाणानि निरूपितानि। 8सु प्रमाणेषु अन्यतमं प्रमाणं भवति अर्थवादः। एवं वेदस्य पञ्चभागाः सन्ति, तत्रापि विधिः मंत्रः नामधेयं निषेधः अर्थवादः इति वेदस्य अन्यतमः भागः भवति अर्थवादः। एवं धर्म प्रमाणरूपेण वा वेद विभागरूपेण वा एवं अर्थवादस्य चिन्तनं कर्तुं शक्यते इति ग्रन्थः निरूपयति। एवं निषेधार्थवाद विषयेपि चिन्तनं भवति। एवं अर्थवादस्य विभागत्रयं वार्तिकेषु विरोधे गुणवादस्यात् अनुवादोदार्थे भूतार्थवादस्तद्धानात् अर्थवादस्त्रिधा मतः इति अर्थवादानां विभागत्रयं भवति इत्यपि निरूपणं दृश्यते। एवं गुणवादस्य उदाहरणं समन्वयः, अनुवादस्य उदाहरणं समन्वयः, एवं भूतार्थवादस्यापि समन्वयः अत्र अस्मिन् ग्रन्थे प्रदर्शितः। क्वचित् परकृतिः पुराकल्पः निन्दा प्रशंसा इत्येवं रूपेण चतुर्धा मीमांसा परिभाषादि ग्रन्थेष्वपि विवरणं दृश्यते। वस्तुतः विभागस्य द्वयं वा अङ्गीक्रियतां, त्रयं वा अङ्गीक्रियतां, चतुर्धा वा अङ्गीक्रियतां, कदाचित् अन्तर्भावः तत्रैव अन्तर्भावो भवति अथवा प्रकारान्तरेणापि ईशत अंशतः भेदं स्वीकृत्य एवं विभागाः तत्तद्ग्रन्थेषु प्रदर्शिताः भवन्ति। अर्थवादानन्तु विभागः यः कोऽपि वा भवतु विधिवाक्येन साकम् एकवाक्यतां प्राप्य अर्थवादः धर्मे प्रमाणं भवति इति चिन्तनम्। एवम् अस्माभिः अस्मिन् पाठे अर्थवादस्य लक्षणम् अर्थसङ्ग्रहानुसारेण, अर्थवादस्य विभागः पूर्वं विभागद्वयं चिन्तितं, विधिशेषाः निषेधशेषाः इति, प्रकारान्तरेण गुणवादः अनुवादः भूतार्थवादः इति अर्थवादानां विभागत्रयम् इति विवरणं दृश्यते। यद्यपि अर्थसङ्ग्रहाख्ये ग्रन्थे अन्ते अर्थवादविवरणं दत्तमस्ति, अस्माभिस्तु पूर्वमेव सौविध्यानुसारेण पूर्वमेव कृतः अस्ति। एवम् आहत्य अस्मिन् पाठ्यक्रमे अर्थसङ्ग्रहानुसारेण येषां विषयाणां निरूपणं दृश्यते। एवं मीमांसा शास्त्रप्रवेशिनी इति ग्रन्थानुसारेण विवरणं दृश्यते। एवं ग्रन्थद्वयाधारेण विवरणं पश्यामः इति उक्त्वा एतावत्पर्यन्तं भवद्भिः अयं पाठः श्रुतः। अतः सर्वेभ्यः धन्यवादाः।